वागर्थविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। सर्वेभ्यो नमो नमः। मम नाम सौम्यसरिता महाराणा। अहं केन्द्रीयसंस्कृतविश्वविद्यालय श्रीरणवीरपरिसरस्य शिक्षाशास्त्री प्रथमवर्षस्य छात्रा अस्मि। मम अनुक्रमाङ्कः भवति 370। मम पत्रं भवति द्वितीयपत्रम् अर्थात् अधिगमविकासयोः मनोविज्ञानम्। अस्य चतुर्थी अन्वयमध्ये मम विषयः भवति बुद्धेः सम्प्रदायप्रकाराश्च। अस्मिन् विषये अहं किञ्चित् वक्तुम् इच्छामि। बुद्धेः सम्प्रदायप्रकाराश्च विविधजीवेषु मानवीयबुद्धिकरणादि श्रेष्ठो मन्यते। बुद्धिरेव मानवं प्रसुभ्यं पृथक् करोति। मानवस्यात् न्यायः एतयोः योग्यताया विषये परिज्ञानस्य प्रयासः आदिकालात् प्रचलिताः वर्तन्ते। विश्ववाङ्मयेषु पुरातने भारतीयवाङ्मये अपि बुद्धिसन्दर्भे प्रस्तुतो वर्तते। भारतीयदर्शने बुद्धेः प्रकृतिविकासयोः प्रथमं चरणं महत्त्वपूर्णरूपेण मनोविज्ञानरूपा बुद्धिरिति कथ्यते। बुद्धेः स्मृतिसंस्कारो विद्यते। बुद्धिः शास्त्रेषु त्रिधा विभज्यन्ते यथा सात्विकी, राजसी, तामसी चेति। आदिशङ्कराचार्यपादस्थज्ञानं बुद्धिवन्तः इति मन्यते। बुद्धेः प्रकृति साम्प्रतिकयुगे बुद्धिः ज्ञानरूपा मन्यते। एतानुमानिता ज्ञान शक्तिरूपेण स्वीक्रियते यतोहि तस्य ज्ञान प्रत्यक्षरूपेण नैव भवति। प्रस्तुतक्रियाभिः व्यवहारश्च जायते। यदा कश्चन बालकः स्वकीयपाठ्यविषये मनेभ्यः शीघ्रं समाधानं प्रस्तुतौ शक्नोति सोऽपि मेधावी इति मन्यते। बुद्धेः परिभाषा। बुद्धिः मानवस्य मूर्तयोग्यता वर्तते। यद्यपि बुद्धेः परिभाषा दुष्करा वर्तते तथापि मनोवैज्ञानिकाः एतस्य विविधाः परिभाषा प्रस्तुतवन्तः। परिभाषाणां वर्गीकरणं 4 वर्गेषु प्रचलिता वर्तते। यथा अधिगम योग्यताः सम्बन्धिनः परिभाषा। एतस्मिन् वर्गे बुद्धेः ता परिभाषा समागच्छन्ति यासु बुद्धिः अधिगमस्य योग्यतारूपेण निरूपिता वर्तते। एतस्य मतस्य सार्थकेषु हविहास वकिधम डियर्बन् इति। द्वितीय समायोजना योग्यता सम्बन्धिन्यः परिभाषाः। एतस्मिन् वर्गे विदुषां तां परिभाषाः समाविशन्ति ये हि बुद्धिसमायोजनस्य योग्यतामेव मन्यते। एतासु विदुषु काल्विन् महोदयः, मन् महोदयः चेति प्रमुखाः वर्तन्ते। काल्विन् महोदयस्य मतानुसारं बुद्धिः साङ्ख्यमता वर्तते या हि जनाः नूतनायाः परिस्थितौ समायोजनं साहाय्यं करोति। तृतीयतः चिन्तनयोग्यतासम्बन्धिन्यः परिभाषाः। अत्र चिन्तनेन आशय अमूर्तचिन्तनात् वर्तते। चतुर्थतः समग्रयोग्यतासम्बन्धिन्यः परिभाषाः। एतस्मिन् वर्गे ताः परिभाषाः परिगणिताः भवन्ति यासु योग्यतानां समग्रतायाः बलं दीयते। बुद्धेः प्रकाराः। बुद्धिः त्रिधा विभज्यन्ते यथा मूर्तबुद्धिः, अमूर्तबुद्धिः, सामाजिकबुद्धिः चेति। मूर्तबुद्धिः व्यावहारिकबुद्धिः इत्यपि कथ्यते। मूर्तवस्तूनां विषये चिन्तनं यथा आवश्यकतानुरूपं तस्मिन् परिवर्तनं सम्पादनम् अपि विधीयते अमूर्तबुद्धिः। एतस्य अन्यो नाम सैद्धान्तिकबुद्धिः इत्यपि वर्तते। सामाजिकबुद्धिः
बुद्धिः तृतीयभेदः थॉर्नडाइक महोदय 1920 विकसित सामाजिकबुद्धिः इति वर्तते। एतादृशबुद्धिः राजनैतिकेषु धार्मिकेषु सामाजिकेषु च नेतृषु स्फुटं परिदृश्यते इति उक्त्वा विरमामि। जयतु संस्कृतं, जयतु भारतम्।